श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्थाय हेलासागरतारिणे। सीताशोकविनाशाय राममुद्राधराय च रावणस्य कुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय व्याकाशोदरगामिने वनपालशिरश्चेदलङ्काप्रासादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्रिजयदात्रे च रामदूताय ते नमः। अक्षस्य वधकर्त्रे च ब्रह्मापाशनिवारिणे लक्ष्मणाङ्गमहाशक्तिघातक्षतविनाशिने अक्षस्य वधकर्त्रे च ब्रह्मापाशनिवारिणे लक्ष्मणाङ्गमहाशक्तिघातक्षतविनाशिने। సింపుల్ గా ఇదిగోండి మీరు విత్డ్రా అని చెప్పి క్లిక్ చేశారు అంటే మీరు ఇదిగోండి 256 రూపీస్ అని చెప్పి నేను ఎంటర్ रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। वृक्षवानरवीरौघप्राणदाय नमो नमः। परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे